श्रीमन्नारायणीयं दशकं 44 गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वो गर्गमुनिः त्वद्गृहं विभो गतवान् नन्दोतनन्दितात्मा प्रन्दिष्टं मानयन्नमुम्यमिनां मन्दस्मिधार्द्रमूचे त्वत्समस्कारान् विधातु मुत्सुगदी यदुवंशाचार्यत्वात् सुनिपृतमिदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो अनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नाम रहसि विभो कृषिधातुनकाराभ्यां सत्तानन्दात्मतां किलाभिलपत् जगतगकर्षित्वं वा कथय दृशिः कृष्ण नाम ते व्यदनोत् अन्यांश्च नाम भेदान् व्याकुर्वन्नक्रजे च रामादीन् अतिमानुषानुभावं न्यगधत्वाम् अप्रकाशयन् पित्रे स्नुह्यति यस्तव पुत्रे मुह्यति सनमायिकै पुनः शोकैः दृह्यति यः स तु नश्येत् इत्यवदत्ते महत्त्वं ऋषिवर्यः जेष्यति बहुधरदैत्यान् नेष्यति निजबन्धुलोकममलपदं श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूति मृषिरुचे अमुनैव सर्वदुर्गं तरितास्तकृतास्तमत्र तिष्ठध्वं हरिरेवेत्यन विलपन् इत्यादि त्वामवर्णयत्स मुनिः गर्गेत निर्गतेऽस्मिन् नन्दितनन्दादि नन्द्यमानस्त्वं मद्गदमुद्गदकरुणो निर्गमय श्रीमरुत्पुराधीश श्रीहरये नमः श्री पोन्नु गुरुवायूरप्पने शरणं श्री चोट्टानिक्करे भगवति अम्मये शरणं आनंद चिन्मयने शरणं नारायण अखिल गुरो भगवन्नमस्ते सर्वत्र गोविंद नाम संकीर्तनं गोविंदा गोविंदा।